ईशावास्यमिदगुं सर्वं यत्किञ्च जगत्यां जगत् तेन त्यक्तेन भुञ्जीथा मा गृद्धकस्य स्विद्धनम् ॐ कुर्वन्नेवेह कर्माणि जिजीविषे क्षतगुं समाः एवं त्वयि नान्यथेतोऽस्ति न कर्म लिप्यते नरे असूर्यानामते लोका अंधेन तमसावृताः तागस्ते प्रीत्याभिगच्छन्ति ये केचात्महनो जनाः अनेजदेकं मनसो जवीयो नैनत्ते वा आप्नुवन् पूर्वमार्षत् तद्धावतो ज्ञानत्येति तिष्ठत्तस्मिन्नपो मातरिष्वा दधाति तदेजति तन्नैजति तद्दूरे तद्वान्तिके तदन्तरस्य सर्वस्य तदु सर्वस्यास्य बाह्यतः यस्तु सर्वाणि भूतान्यात्मन्येवानुपश्यति सर्वभूतेषु चात्मानं ततो न विजुगुप्सते ॐ यस्मिन् सर्वाणि भूतान्यात्मैवाभूद्विजानतः तत्र को मोहक शोक एकत्वमनुपश्यतः सपर्यकाच्छुक्रमकायमव्रणमस्नाविरगुं शुद्धमपापविद्धं कविर्मनीषी परिभूस्वयंभूर्याथा तथ्यतोऽर्थान् व्यदधाच्छाश्वतीभ्यः समाभ्यः अन्धन्तमः प्रविशन्ति ये विद्यामुपासते ततो भूय इव ते तमोय उ विद्याया गुंरताः अन्यदेवाहुर्विद्ययान्यदाहुरविद्यया इति शुश्रुमधीराणान्येनस्तद्विचक्षिरे विद्याञ्च विद्याञ्च यस्तद्विदोभयगुंसः अविद्यया मृत्युन्तीर्त्वा विद्यया मृतमश्नुते अन्धन्तमः प्रविशन्ति ये सम्भूतिमुपासते ततो भूय इव ते तमोय उ सम्भूत्यागुंरताः अन्यदेवाहुः सम्भवादन्यदाहुरसम्भवात्
इति शुश्रुमधीराणायेन स्तद्विचक्षिरे सम्भूतिं च विनाशं च यस्तद्विदो भयगुंसः विनाशेन मृत्युं तीर्त्वा सम्भूत्यामृतमश्नुते हिरण्मयेन पात्रेण सत्यस्यापि हितं मुखम् तत्त्वं पूषन्न पावृणु सत्यधर्माय दृष्टये पूषन्निकर्षेयमसूर्यप्राजापत्यव्यूहरश्मीन् समूहतेजो यत्ते रूपं कल्याणतमन्तत्ते पश्यामि योऽसावसौ पुरुषः सोऽहमस्मि ॐ वायुरनिलममृतमथेदं भस्मान्तगुं शरीरम् ॐ क्रतो स्मर कृतज्ञ स्मर क्रतो स्मर कृतज्ञ स्मर ॐ अग्नेनय सुपथाराये अस्मान् विश्वानि देववयुनानि विद्वान् युयोध्यस्मज्जुहुराणमेनो भूयिष्ठान्ते नम उक्तिं विधेम ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्छ्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्ति